संसदि प्रवर्तमाने गतिरोधमध्ये विधायि कार्याणि सूचिबद्धानि। हिंडनबर्ग प्रतिवेदने जेपीसी अभियाचना प्रकरणे सदनस्य कार्यजातं बाधितम्। भाजपा कांग्रेस दल मध्ये आरोप प्रत्यारोप स्थितिः पुनरपि आचर्यमाणा। भारतस्य अध्यक्षतायां G20 मन्त्रणायाः श्रृंखला आयोज्यमाना अस्ति। मुंबई नगरे प्रथमं तावत् G20 व्यापार निवेश कार्य समूहस्य मन्त्रणा आयोज्यमाना। अद्य केन्द्रीय मन्त्री पीयूष गोयलः मन्त्रणायाः औपचारिक रूपेण उद्घाटनं करिष्यति। G20 इत्येतस्य अन्तर्गतं विशाखापट्टनं गान्धीनगरयोः आयोज्यमानोपवेशनयोः अद्य अन्तिमं दिनं। भविष्ये नगर निर्माणदिशि विधीयमानस्य निवेशस्य संवर्धनम् अधिकृत्य चर्चा विहिता। गान्धीनगरे तावत् वैश्विक व्यापार निवेशं समेधितुं चर्चा जायमाना। कृष्णांगारखण्डानां सप्तमचक्रीया प्रतिक्रोश प्रक्रिया अद्य नवदिल्ल्याम् आरप्स्यते। कृष्णांगार मन्त्रालयः राष्ट्रस्य आर्थिक विकासे अथ कृष्णांगार क्षेत्रे आत्मनिर्भरतां प्राप्तुम् अस्ति प्रतिबद्धः। म्यांमार देशे सैन्य जुंटा इत्यनेन कृतं विपक्ष विरोधे कार्याचरणम्। सूकी इत्येतस्य NLD दलं समित्य 40 राजनैतिक दलानि निरस्तानि। नवसैन्य नियमानुसारं पुनः पञ्जीकरणे विफलताम् आलक्ष्य कार्याचरणम्। अपि च क्रीडावार्तासु भारतीय पादकन्दुकदलेन जितं ट्राई नेशन फुटबॉल स्पर्धा। भारतेन किर्गिजस्तान गणराज्यं 2-0 इत्यन्तरालेन पराजित्य एषः पुरस्कारः विजितः। संदेश झिंगनः अथ दलनायक सुनील छेत्री गोलकं कृतवन्तौ। अपि च मैड्रिड ओपन बैडमिंटन इत्यत्र अद्य भारतस्य शीर्ष क्रीडकेषु जयस्य उत्तरदायित्वम्। तत्रैव सिन्धु श्रीकान्तेनापि भद्रप्रदर्शनस्य आशा। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। संसदि प्रवर्तमाने गतिरोध मध्ये अद्य द्वयोः सदनयोः विधायि कार्याणि सूचिबद्धानि सन्ति। लोकसभायाम् ऐषमः कॉम्पिटिशन अमेंडमेंट इति विधेयकम् अथ बायोलॉजिकल डाइवर्सिटी अमेंडमेंट इति विधेयकं विचारार्थम् अभ्युपगमनार्थं च उपस्थापयिष्यते। तत्रैव राज्यसभायाः कृते हिमाचल प्रदेश छत्तीसगढ़योः कतिपय जातीनाम् अनुसूचित जनजात्यां समावेशनपरं विधेयकद्वयं प्रस्तावितम् अस्ति। यद्यपि द्वयोः सदनयोः गतदिने अपि कोलाहलः समाचरितः, येन किमपि कार्यजातं नैव सम्पन्नम्। लोकसभाध्यक्षः अथ राज्यसभायाः सभापतिः सदनयोः सञ्चालनाय प्रयासं कृतवन्तौ, परं तयोः निवेदनं परामर्शं वा न कोऽपि श्रुतवान्। सत्तापक्ष विपक्ष मध्ये च आरोप प्रत्यारोप विरोधः प्रवर्तमानः लक्षितः। भारतस्य अध्यक्षतायां देशे G20 इत्येतस्य समूहस्य मन्त्रणाः आयोज्यमानाः सन्ति। मुंबई नगरे प्रथमं तावत् G20 व्यापार निवेश कार्य समूहस्य मन्त्रणां केन्द्रीय मन्त्री पीयूष गोयलः अद्य औपचारिक रूपेण उद्घाटयिष्यति। G20 व्यापार निवेश कार्य समूहस्य एषा प्रथमा मन्त्रणा गतदिने अनौपचारिकतया मुंबई नगरे समारब्धा आसीत्। एतस्मिन् उपवेशने G20 सदस्य देशानां शताधिकाः प्रतिनिधयः, आमन्त्रित देशाः, अन्ताराष्ट्रिय संघटनानि च वैश्विक व्यापार निवेश समेधने विमर्शं कृतवन्तः। G20 इत्येतस्य अन्तर्गतं चण्डीगढे अद्य प्रभृति कृषि कार्य समूहस्य द्वितीया कृषि प्रतिनिधि मन्त्रणा आयोज्यते। अत्र त्रिदिनात्मके महत्वपूर्णोपवेशने भारतेन समं 19 सदस्य राष्ट्राणि अथ 10 आमन्त्रित देशानां 10 अन्ताराष्ट्रिय संघटनानां च प्रतिनिधयः सहभागं कुर्वन्ति। उपवेशने सुदृढ़ कृषि खाद्य सुरक्षा प्रकरणे विचार विमर्शः भविष्यति।
मन्त्रणायाः प्रथमे दिने अद्य AMIS इत्येतस्य त्वरितप्रतिक्रियामञ्चस्य आयोजनं करिष्यति। गान्धीनगरे पर्यावरण जलवायु स्थिरता कार्यसमूहस्य अन्तर्गतम् आयोज्यमानस्य द्वितीयोपवेशनस्य अद्य अन्तिमं दिनम् अस्ति। उपवेशने G20 समूहस्य प्रतिनिधयः सम्मिलितकार्यप्रधानपरिणामबलेन निर्धारितप्राथमिकतासम्बद्धेषु प्रमुखप्रकरणेषु चर्चां कृतवन्तः। एतस्मिन् आयोजने 30 देशानां नैकेषाम् अन्ताराष्ट्रियसङ्घटनानां च प्रतिनिधयः सहभागितां कुर्वन्ति। एतेषु आमन्त्रितदेशानाम् 11 अथ च अन्ताराष्ट्रियसङ्घटनानां 14 प्रतिनिधयः सम्मिलिताः सन्ति। G20 इत्येतस्य अध्यक्षतायाः अन्तर्गतम् आधारभूतकार्यकारी समूहस्य द्विदिनात्मिकी द्वितीया मन्त्रणा आन्ध्रप्रदेशस्य विशाखापट्टनम नगरे गतदिने प्रारब्धा आसीत्। अद्य मन्त्रणायाः अन्तिमं दिनम् अस्ति। मन्त्रणायाः विषयः भविष्यत्काले नगराणां वित्तपोषणं समावेशी यथानुकूला सुदृढ़ा च इति आसीत्। सम्मेलने भविष्ये नगरनिर्माणदिशि विधीयमानस्य निवेशस्य संवर्धनम् अधिकृत्य अथ समग्र विकासलक्ष्यप्रापणार्थं विमर्शः कृतः, यत्र प्रतिभागिनः भारतस्य अध्यक्षताम् अपि प्रशंसितवन्तः। प्रधानमंत्री श्री नरेंद्र मोदी नवदिल्ल्यां भाजपा दलस्य केंद्रीय कार्यालयीय विस्तारस्य लोकार्पणं कृतवान्। अत्रावसरे भाजपा दलस्य राष्ट्रीय अध्यक्षः JP नड्डाः अथ दलस्य सर्वे वरिष्ठाः नेतारः, सांसदाः, पदाधिकारिणः अथ गणमान्याः जनाः उपस्थिताः आसन्। प्रधानमंत्री नरेंद्र मोदी केंद्रीय कार्यालय विस्तारं निरीक्षितवान्। प्रधानमंत्री मोदी भाजपा केंद्रीय कार्यालय विस्तारस्य अनन्तरं लोकार्पणावसरे पूजाम् अपि अनुष्ठितवान्। अत्रान्तरे प्रधानमंत्री मोदी केंद्रीय कार्यालय विस्तार परिसरे पंडित दीनदयाल उपाध्यायस्य प्रतिमाम् अपि अनावृतवान्। सममेव प्रधानमन्त्रिणा श्यामा प्रसाद मुखर्जी पंडित दीनदयाल उपाध्याय वर्ययोः प्रतिमयोः पुष्पाञ्जलिः अपि अर्पितः। संस्कृत लिथुआनियन भाषयोः मिथः समानतां निध्याय दिल्ल्याः हरकोर्ट बटलर सीनियर सेकेंडरी स्कूल इति विद्यालय परिसरात् बहिः एका चित्रप्रदर्शनी आयोजिता। भारते लिथुआनिया देशस्य राजदूतपदासीनया सुश्री डायना मिक्विचिनी द्वारा आयोजिता एषा चित्रप्रदर्शनी जनसामान्य कृते अतीव महत्वपूर्णा आसीत्। यतोहि अत्र लिथुआनिया देशस्य एव चित्रकारेण लीनस् इत्यनेन संस्कृत लिथुआनियन भाषयोः 10 शब्दाः सविशेषं चित्रिताः आसन्, येन संस्कृतं लिथुआनियन भाषां चान्तरा अद्भुत समानता स्पष्टं परिलक्षिता। Sanskrit very similar to our language. There you can find 10 words written in not written in Sanskrit, in Hindu, but you can read like in Sanskrit, and down you can find a word written in Lithuanian language. Also you can find windows. Those windows came from Lithuania, small villages from Lithuania, traditional houses. Also you can find a traditional pattern of Lithuania. It's a folk pattern. They're using that pattern a lot in Lithuania. अवधेयं यत् संस्कृत लिथुआनियन भाषयोः मध्ये समानतां सांकेतिकरूपेण प्रतिपादयितुं ये शब्दाः चित्रमाध्यमेन प्रदर्शिताः आसन्, ते समेऽपि शब्दाः संस्कृत लिथुआनियन शब्दकोशात् समाहृताः आसन्, ये हि वस्तुतः भारत लिथुआनिया देशयोः संस्कृतेः कृते अपि एकः विशेषकोशः अस्ति। एतस्मिन् सन्दर्भे भारते लिथुआनिया देशस्य राजदूतवर्यया समं संवादं साधितवान् अस्मदीयः वार्ताहरः नारायणदत्त मिश्रः। We have Her Excellency Ms. Diana Mikvichiene, who is the ambassador of Lithuania in India. Ma'am, first of all, I wanted to know the importance of this street art actually. Well, street art is always important because it brings the message of arts to the street, to the people who may not have time or opportunities to visit art galleries. So I think it's very, very important in amplifying the art messages.
But second thing, of course, is the content of the art. So in this case, we wanted to bring the message, a very peculiar message from my country, Lithuania, through our historical and linguistic connection that we share with India, and that is the connection between Lithuanian and Sanskrit languages, which is, in fact, Lithuanian language is officially recognized by scientists as being the closest living sister language of Sanskrit. Could you please elaborate some similarities between Lithuanian and Sanskrit? Well, we have identified a huge number of words which sound identical, and you see several of them depicted here in Lithuanian and in Sanskrit, in Devanagari script. In fact, there are many, many more. Several years ago, we published this nice dictionary, a symbolic dictionary of Lithuanian and Sanskrit words. There are 108 words, and it's a very specifically chosen sacred number of words, which is just a good beginning because we can produce many. अद्य दुर्गाष्टमी अस्ति एषा महाष्टमी इत्यपि कथ्यते। चैत्रनवरात्रेः अष्टमं दिनं दुर्गाष्टमीति नाम्ना ज्ञायते। एतस्मिन् दिने मातुः दुर्गायाः अष्टमस्वरूपस्य मातुः महागौरी इत्येतस्याः पूजा अनुष्ठीयते। दुर्गाष्टम्यां कन्यापूजनमपि क्रियते। मन्दिरेषु श्रद्धालूनां महान् सम्मर्दः अवलोकयितुं शक्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। यहाँ हमारे शौहर नवाब वाजिद अली शाह का शासन है और उनके